सत्पुत्रस्त्वेक येन प्रणाशनः। ऐश्वर्यदश्चैन्द्रभोगी जैदीहश्चैन्द्रवद्युतिः। ओजस्वी औषधिस्थानश्चोषोदश्चोदनप्रियः। औदार्यशीलस्त्वौपमेय औग्रस्त्वौन्नत्यदायकः। औदार्यस्त्वौषधाकारस्त्वौषधिस्त्वौषधधारकः। अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः। अन्धकारिसुतोऽन्धत्वहारी ह्यम्बुजलोचनः। अस्तमायोऽमराधीशो ह्यस्पष्टोऽस्तोकपुण्यदः। अस्तामित्रोऽस्तरूपश्च स्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारक्रौञ्चधारणः। कामदः कारणः काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः। कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः। कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः। कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत्। कामरूपः कल्पतरुः कान्तः कल्पितदायकः। कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः। कलुषघ्नः क्रियाशक्तिः कठोरकवचीकृतिः। कोमलाङ्गः कुहूप्रीतः कुत्सितघ्नः कलाधरः। ख्यातखेटधरप्रदः खेचरेश ख्यातेह केचरस्तुतः। खरतापहरः कस्तः खेचरः केचराश्रयः। खण्डेन्दुमौलितनयः खेला खेचरपालकः। हस्तप्रियः खण्डिताघ केचरीजनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः। गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। घण्टानादप्रियो घोराघौघनाशो घनप्रियः। घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः। घृणी घृणाकरो घोषो घोरदैत्यापहारकः। घटितैश्वर्यसन्दोहो घनार्थी घनविक्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः। चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः। चित्रचेलश्चित्रतरश्चिन्तनीय चमत्कृतिः। चोरघ्नश्चतुरश्चारुचामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः। छादिताङ्गश्छद्महन्त्रा छेदिताखिलपातकः। छटीकृतमहाक्लेश छत्रीकृतमहायशाः। छेदिताशेषसन्तापश्चरितामृतसागरः। छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्नसंशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः। जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः। जयी जितेन्द्रियो जेत्रा जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्भारिवन्द्यो जयदो जगज्जनमनोहरः। जगदानन्दजनको जनजाड्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः। जितामायो जितक्रोधो जितदम्भो जनप्रियः। जञ्झूनिलमहावेगो झटिताशेषपातकः। झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः। ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः। भवपाशप्रभञ्जनः। येणाङ्कधर सत्पुत्रस्त्वेक येन प्रणाशनः। ऐश्वर्यदश्चैन्द्रभोगी जैदीहश्चैन्द्रवद्युतिः। ओजस्वी औषधिस्थानश्चोषोदश्चोदनप्रियः। औदार्यशीलस्त्वौपमेय औग्रस्त्वौन्नत्यदायकः। औदार्यस्त्वौषधाकारस्त्वौषधिस्त्वौषधधारकः। अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः। अन्धकारिसुतोऽन्धत्वहारी ह्यम्बुजलोचनः। अस्तमायोऽमराधीशो ह्यस्पष्टोऽस्तोकपुण्यदः। अस्तामित्रोऽस्तरूपश्च स्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारक्रौञ्चधारणः। कामदः कारणः काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः। कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः। कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः। कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत्। कामरूपः कल्पतरुः कान्तः कल्पितदायकः। कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः। कलुषघ्नः क्रियाशक्तिः कठोरकवचीकृतिः। कोमलाङ्गः कुहूप्रीतः कुत्सितघ्नः कलाधरः। ख्यातखेटधरप्रदः खेचरेश ख्यातेह केचरस्तुतः। खरतापहरः कस्तः खेचरः केचराश्रयः। खण्डेन्दुमौळितनयः खेला खेचरपालकः। हस्तप्रियः खण्डिताघ केचरीजनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः। गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। घण्टानादप्रियो घोराघौघनाशो घनप्रियः। घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः। घृणी घृणाकरो घोषो घोरदैत्यापहारकः। घटितैश्वर्यसन्दोहो घनार्थी घनविक्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः। चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः। चित्रचेलश्चित्रतरश्चिन्तनीय च मत्कृतिः। चोरघ्नश्चतुरश्चारुचामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः। छादिताङ्गश्चद्महन्ता छेदिताखिलपातकः। छटीकृतमहाक्लेश छत्रीकृतमहायशाः। छेदिताशेषसन्तापश्चरितामृतसागरः। छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्न संशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः। जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः। जयी जितेन्द्रियो जेत्रा जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्भारिवन्द्यो जयदो जगज्जनमनोहरः। जगदानन्दजनको जनजाड्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः। जितामायो जितक्रोधो जितदम्भो जनप्रियः। जञ्झूनिलमहावेगो झटिताशेषपातकः। झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः। ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः। भवपाशप्रभञ्जनः। येणाङ्कधर सत्पुत्रस्त्वेक येन प्रणाशनः। ऐश्वर्यदश्चैन्द्रभोगी जैदीहश्चैन्द्रवद्युतिः। ओजस्वी औषधिस्थानश्चोषोदश्चोदनप्रियः। औदार्यशीलस्त्वौपमेय औग्रस्त्वौन्नत्यदायकः। औदार्यस्त्वौषधाकारस्त्वौषधिस्त्वौषधधारकः। अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः। अन्धकारिसुतोऽन्धत्वहारी ह्यम्बुजलोचनः। अस्तमायोऽमराधीशो ह्यस्पष्टोऽस्तोकपुण्यदः। अस्तामित्रोऽस्तरूपश्च स्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारक्रौञ्चधारणः। कामदः कारणः काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः। कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः। कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः। कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत्। कामरूपः कल्पतरुः कान्तः कल्पितदायकः। कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः। कलुषघ्नः क्रियाशक्तिः कठोरकवचीकृतिः। कोमलाङ्गः कुहूप्रीतः कुत्सितघ्नः कलाधरः। ख्यातः खेटधरप्रदः खेचरेश ख्यातेह केचरस्तुतः। खरतापहरः कस्तः खेचरः केचराश्रयः। खण्डेन्दुमौलितनयः खेला खेचरपालकः। खस्तप्रियः खण्डिताघ केचरीजनपूजितः। गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः। गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः। घण्टानादप्रियो घोराघौघनाशो घनप्रियः। घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः। घृणी घृणाकरो घोषो घोरदैत्यापहारकः। घटितैश्वर्यसन्दोहो घनार्थी घनविक्रमः। चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः। चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः। चित्रचेलश्चित्रतरश्चिन्तनीय चमत्कृतिः। चोरघ्नश्चतुरश्चारुचामीकरविभूषणः। चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः। छादिताङ्गश्चद्महन्ता छेदिताखिलपातकः। छटीकृतमहाक्लेश छत्रीकृतमहायशाः। छेदिताशेषसन्तापश्चरितामृतसागरः। छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्नसंशयः। छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः। जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः। जनको जाह्नवीसूनुर्जितामित्रो जगद्गुरुः। जयी जितेन्द्रियो जेत्रा जरामरणवर्जितः। ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः। जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः। जम्भारिवन्द्यो जयदो जगज्जनमनोहरः। जगदानन्दजनको जनजाड्यापहारकः। जपाकुसुमसङ्काशो जनलोचनशोभनः। जनेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः। जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः। जितामायो जितक्रोधो जितदम्भो जनप्रियः। जञ्झूनिलमहावेगो झटिताशेषपातकः। झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः। ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः। टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः। टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः। भवपाशप्रभञ्जनः। येणाङ्कधरसत्पुत्रस्त्वेक येन प्रणाशनः। ऐश्वर्यदश्चैन्द्रभोगी जैदीहश्चैन्द्रवद्युतिः। ओजस्वी औषधिस्थानश्चोषोदश्चोदनप्रियः। औदार्यशीलस्त्वौपमेय औग्रस्त्वौन्नत्यदायकः। औदार्यस्त्वौषधाकारस्त्वौषधिस्त्वौषधधारकः। अंशुमाल्यंशुमालाढ्य अम्बिकातनयोन्नदः। अन्धकारिसुतोऽन्धत्वहारी ह्यम्बुजलोचनः। अस्तमायोऽमराधीशो ह्यस्पष्टोऽस्तोकपुण्यदः। अस्तामित्रोऽस्तरूपश्च स्खलत्सुगतिदायकः। कार्तिकेयः कामरूपः कुमारक्रौञ्चधारणः। कामदः कारणः काम्यः कमनीयः कृपाकरः। काञ्चनाभः कान्तियुक्तः कामी कामप्रदः कविः कीर्तिकृत्कुट्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कल्पितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः कलुषघ्नः क्रियाशक्तिः कठोरकवचीकृतिः कोमलाङ्गः कुहूप्रीतः कुत्सितघ्नः कलाधरः ख्यातखेटधरप्रदः खेचरेशः ख्यातेह केचरस्तुतः खरतापहरः खस्तः खेचरः केचराश्रयः खण्डेन्दुमौळितनयः खेला खेचरपालकः हस्तप्रियः खण्डिताः केचरी जनपूजितः गाङ्गेयो गिरिजापुत्रो गणनाथानुजो गुहः गोप्ता गीर्वाणसंसेव्यो गुणातीतो गुहाश्रयः घण्टानादप्रियो घोरा घौघनाशो घनप्रियः घनानन्दो घर्महन्ता घृणिमान् घृष्टिपातकः घृणी घृणाकरो घोषो घोरदैत्यापहारकः घटितैश्वर्यसन्दोहो घनार्थी घनविक्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्चामरद्युतिः चिन्मयश्चित्स्वरूपश्च चिदानन्दश्चिरन्तनः चित्रचेलश्चित्रतरश्चिन्तनीय चमत्कृतिः चोरघ्नश्चतुरश्चारुचामीकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौळितनूभवः छादिताङ्गश्चद्महन्त्रा छेदिताखिलपातकः छटीकृतमहाक्लेश छत्रीकृतमहायशाः छेदिताशेषसन्तापश्चरितामृतसागरः छन्नत्रैगुण्यरूपश्च छिन्नैनाश्छिन्नसंशयः छन्दोमयश्छन्दगामी छिन्नपाशश्च विच्छदः जगद्धितो जगत्पूज्यो जगज्ज्येष्ठो जगन्मयः जनको जाह्नवीसूनुर्जिता मित्रो जगद्गुरुः जयी जितेन्द्रियो जेत्रा जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जनेश्वरो जगद्व्याप्तो जनजन्मनिबर्हणः जयदो जन्तुतापघ्नो जितदैत्यमहाव्रजः जितामायो जितक्रोधो जितदम्भो जनप्रियः जञ्झूनिलमहावेगो झटिताशेषपातकः झर्झरीकृतदैत्यौघो झल्लरीवाद्यसुप्रियः ज्ञानमूर्तिज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्यविभवष्टङ्कवज्रध्वजाङ्कितः टङ्किताखिललोकश्च टङ्कितैनस्तमो रविः।